ॐ श्रिय नमः ॐ उमायै नमः ॐ भारत्यै नमः ॐ भद्रायै नमः ॐ शर्वाण्यै नमः ॐ विजयायै नमः ॐ जयायै नमः ॐ वाण्यै नमः ॐ सर्वगतायै नमः ॐ गौर्यैनः ॐ वाराह्यै नमः ॐ कमलप्रियायै नमः ॐ सरस्वत्यै नमः ॐ कमलायै नमः ॐ मायायै नमः ॐ मातङ्ग्यै नमः ॐ अपरायै नमः ॐ अजायै नमः ॐ शाकम्भर्यै नमः ॐ शिवायै नमः ॐ चण्ड्यै नमः ॐ कुण्डल्यै नमः ॐ वैष्णव्यै नमः ॐ क्रियायै नमः ॐ श्रियै नमः ॐ ऐन्द्रय नमः ॐ मधुमत्यै नमः ॐ गिरिजायै नमः ॐ शुभगायै नमः ॐ अम्बिकायै नमः ॐ तारायै नमः ॐ पद्मावत्यै नमः ॐ हंसायै नमः ॐ पद्मनाभसहोदर्यै नमः ॐ अपर्णायै नमः ॐ ललितायै नमः ॐ नमः

ॐ हिङ्कार्यै नमः ॐ नमः ॐ सुदिनायै नमः ॐ अचलायै नमः ॐ सूक्ष्मायै परात्पराय नमः ॐ शोभायै सर्ववर्णायै नमः ॐ हरप्रियाय नमः ॐ महालक्ष्मे नमः ॐ महासिद्धये नमः ॐ स्वधायै नमः ॐ स्वाहायै नमः ॐ मनोन्मन्ये नमः ॐ नमः ॐ उद्भूतायै नमः ॐ त्रिसन्ध्याय नमः ॐ त्रिपुरान्तकै नमः ॐ नमः त्रिपदायै नमः ॐ दुर्गायै नमः ॐ ब्राह्मय्यै नमः ॐ त्रैलोक्यवासिन्ये नमः ॐ पुष्करायै नमः ॐ अत्रिसूतायै नमः ॐ गूढायै नमः ॐ त्रिवर्णाय नमः ॐ त्रिस्वराय नमः

ॐ नमः ॐ कामिन्ये नमः ॐ कान्तायै नमः ॐ कामदायै नमः ॐ नमः ॐ सलज्जायै नमः ॐ कुलजायै नमः ॐ नमः ॐ प्रभायै नमः ॐ मदनसुन्दर्ये नमः ॐ वागीश्वर्यै ॐ विशालाक्षै नमः ॐ सुमङ्गलयै नमः ॐ काल्यै नमः ॐ महेश्वर्यै नमः ॐ नमः ॐ भैरव्यै नमः ॐ भुवनेश्वर्यै नमः ॐ नित्यायै नमः ॐ सानन्दविभवायै नमः ॐ सत्यज्ञानायै नमः ॐ तमोपायै नमः ॐ नमः, ॐ महात्रिपुरसुन्दर्यै नमः ॐ दुर्गापरमेश्वर्यै इति दुर्गाष्टोत्तरशतनामावली समाप्त